परिहार द्वारा समस्त मंगल अवाप्ति अर्थं मम त्र्यम्बके देवी नारायणी नमोस्तुते। नमस्त्यस्त महामागे श्रीपीठे शिरपूजिते शङ्खचक्रगदा हस्ते महाकाली नमोस्तुते। यथा पुनः शुद्धोदकाभिषेकं समर्पयामि। श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री अङ्कम्मदेवताभ्यो नमः। विग्रह प्रतिष्ठ महोत्सव अनन्तरे मण्डल पूजा समये पञ्चामृत अभिषेक समर्पयामि। पञ्चामृत स्नानाञ्च करिष्ये। ॐ आप्यायस्परमेतते विश्वदस्सामवृष्टियं तदागायस्य मङ्गले सत्यो जातं प्रपद्यामि। सत्यो जाताय वै नमो नमः। भवे भवेनाच भवे भवस्तान् भगवाजनः सुरभिनामुखाकरद प्रणायोगुं सदार्षद वामदेवाय नमः। ज्येष्ठाय नमस्ते। शुक्रवशे ज्योतिरसे तेजोसे देवावस्वविनात्मने तच्चक्रेण पवित्रेण ततो सूर्यस्य रश्मिभिः अघोरेभ्यो निघोरेभ्यो घोरघोरधनेभ्यः सर्वेभ्यः सर्वसर्वे मदमान् मदमागमस्तु सूर्यः मातृर्गा वा भवन्तु नः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गे प्रचोदयात्। श्री अङ्कम्मतदेवताभ्यो नमः। मधु अभिषेकं समर्पयामि। मधुना स्नापयामि। स्वादपवश्वदिव्याय जन्मने स्वातलेन्द्राय सहवे नाम्ने स्वातमित्राय वरुणाय वायवे बृहस्पतये परमात्मदाभ्यः ईशानः सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणाधिपति ब्रह्मा शिवाम्यात्य सदाशिव। श्री अङ्कम्मतदेवताभ्यो नमः। देवताभ्यो नमः। फलोदाभिषेकं समर्पयामि। फलस्नानं समर्पयामि। श्री अङ्कम्मतदेवताभ्यो नमः। श्रीकरा पञ्चामृताभिषेकानन्तरं कर्पूरनीराजनं वासयामि। नमः। मेनकात्मयायै नमः। अर्ध अङ्गायै नमः। निशुम्भसुरमर्थिन्यै नमः। त्रिलोकबन्धायै नमः। रुद्राण्यै नमः। सर्वसम्पत्प्रदायै नमः। शुम्भदैत्यहरायै नमः। साध्वे नमः। रक्तबीजप्रपञ्चिन्यै नमः। चतुर्भुजप्रभायै नमः। अष्टभुजायै नमः। सहस्रभुजायै नमः। अयुतभुजायै नमः। चन्द्रामुण्डहरायै नमः। श्यामायै नमः। त्रिपुरसुन्दर्यै नमः। वसिष्ठकश्यपादीनां सर्वसम्पत्प्रदायिन्यै नमः। कृपशीलायै नमः। वेदवेद्यायै नमः। वरदायै नमः। सर्वमङ्गलायै नमः। शुभायै नमः। वनर्मये नमः। नमः। कान्तायै नमः। कामाक्ष्यै नमः। घोरसम्भवायै नमः। अनुग्रहप्रदायै नमः। वृत्तये नमः। अनगायै नमः। हरिवल्लभायै नमः। अशोकायै नमः। देवी नमोस्तुते। महाकाली महालक्ष्मी महासर।